प्रतिरन्तो जीव सीता पूर्वया निविदाहो मे भयं भगं मित्रमदिति अर्जमाणं वरुणगो सोममश्विना सरस्वतीना ऋतस्रवः स्वतिनः पोखा विश्ववेदाः स्वतिन तारक्षो हरिष्ठनेमेः स्वस्ति नो बृहस्पतिर्ददातो तः पिष्णिमातरः सुतैतजुमय अग्नि दिवा मनवः अहो देवो भद्रङ्गरणे विहे शृणुयामः देवा भद्रं पश्येम चविर्यजद्राः शिरेरङ्गैस्तनवैर्व्यसेमयि देवैदं जदायुः शतमिन्नु शरदो हरति जरशन्दनो नाम पुत्राशो यत्र पितरो भवन्ति हैद्युबुलयको निरन्तोः अदितिर्दौरतिरन्तरिक्षमदितिर्माता सविता सपुत्रः विश्वे देव अदितिः पञ्च जना अदितिर्जातमदितिर्जनितम् तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिराप शान्तिरोखदयः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव